इत्रुस्तोत्र मार्कण्डेय उवाच एवं तु स्तोतस्य तेजसूराशितः प्रादुर्बभूव सहसा गगनव्याप्तिकारकः तद्दृष्ट्वा सुमात्तेजः समाच्छाद्य स्थितं जगत् गत्वा रुचिः इदं जगौ रुचिर्वाच अर्चितानामूर्तानां पितॄणाम् दीप्त तेजसाम् नमसमी सदाषा ध्याना दिव्य चुषाइंद्रादीना चेता दक्ष मारीचा सप्तर्षीण तथान्यमस्यामी का मददा मन्वादीना चेता सूर्याचंद्रवशोस्था नमस्यामहं नमस्याम सर्वान् पितृन्नप्युदधावपि नक्षत्राणां ग्राणां च वायु अग्न्योर्नभस्तथा द्यावापृथिव्योश्च तथा नमस्यामि कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्य तथा लोकेषु सप्तसु स्वायम्भुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पीतरं जगतामहम् अग्निरूपांस तथा एवान्यन् नमस्यामी पित्रुं अहम् अग्निसोममयम् विश्वम् यते तद् अशे शताह ये चते जसीये चैते सोमसूर्याग्निमूर्तया जगत् स्वरूपिनश्चैव तथा ब्रह्म स्वरूपिना ते अखिलेभ्यो अकेले पितृभ्यो योगिब्यः नमो नमो नमस्ते स्तु प्रसीदन्तु स्वधा भुजः मार्कण्डेय उवाच एवं ततस्तेन तेजसो मुनिसत्तमः निष्क्रमुस्ते पितरो भासयन्तो दिशो दश निवेदनं च यत्तेन पुष्पगन्धानुलेपनम् तद्भूषितानथ सतान् ददृश्ये पुरतः स्थितान् भक्त्या पुनरेव कृताञ्जलिः नमस्तुभ्यं नमस्तुभ्यम् इत्याह पृथगादृतः इति श्रीगरुडपुराणे रुचिकृतं पितृस्तोत्रं सम्पूर्णम्